गुरर्ब्रह्मा गुरषु गुरद महेश गुरु परब्रह्म तस्मै श्री गुरवे भक्त सद्गुरु नम श्री मामा महाराज की जय भक्तवत्सलक्ता सद्गुरु मातुश्री शकुंतलाताई की जय अवधूत परमपूज्य सद्गुरु तीर्थरूप श्री शिरीषदादा कौडे आणि सद्गुरु श्री अनिरुद्धदादा अक्टे यांच्या अमलान चरणी सविनय साष्टांग प्रणाम करून श्रीमद्भगवद्गीतेचं पठन आपण सुरू करूया शाताकारं भुजगशयनं पद्मनाभं सुरेश गगनसदृशं मेघवर्णं शुभांग लक्ष्मीकांतं कमलनयनै योगिभिर्ध्यानगम्यौ वंदे विष्णुंवयरम सर्वोकनाथम ओं श्रीपरमात्म नमाराण नमस्कृत्य नरें च नरोम दीवी सरस्वती व्यास ततो मुदीरिए अथ श्रीमद् गीता अथ प्रथमोध्याय धृतराष्ट्र उवाच धर्मक्षेत्रे कुरुक्षेत्रे कुक्षे समेता मामकाः मा पांडवाश्चुत संजय संजय उवाच दृष्ट्वा तु पाण्डवानीकौ व्यूढम् दुर्योधनस्तदा आचार्यमुपसङ्गम्य राजावचनमब्रवीत् पश्यैताम् पाण्डुपुत्राणामाचार्यमहती च मूम् व्यूढान्द्रुपदपुत्रेण तव शिष्येण धीमता अत्र शूरा महेश्वासा भीमुन सयुधि युयुानो विराट द्रुपद्च महारथ धृष्टेतुच्चे काशिराज वीर्यवान्जिकुभोज्य नरपुंगव युधाच विक्रंत मौजा वीर्यवान् सौभद्रो द्रौपदेयाश्च सर्व एव महारथाः अस्माकन्तु विशिष्टा ये तान्निबोध द्विजोत्तम नायका मम सैन्यस्य सञ्ज्ञार्थं तान् ब्रवीमि ते भवान् भीष्मश्च कर्णश्च कृपश्च <Sessimus> समितै जयः विकर्णश्च सौमदत्तिस्तथैव च अन्ये च बहवः शूरा मदर्थे त्यक्तजीविताः नानाशस्त्रप्रहरणा सर्वे युद्धविशारदाः

कुरु वृद्ध पितामह सिंहनाद विनद्योच्च शंखम दध्म प्रतापवान् तत शंखाश्च भैर्य पणवानक गोमुखा सह सैवाभ्य हन्यंत सशब्दस्तुमुलो भवत् तत्स्वे तैर हैर युक्ते महत्स्यंदने स्थितौ माधवा पांडवशचिव दिव्यायु शंखायु प्रदद्ध मतुह पायचञ्जन्यम् रुषी महाशंखम भीमकर्मावृकोदरः अनन्तविजयं राजा कुन्तीपुत्रो युधिष्ठिरः न कुलः सह देवश्च सुघोषमणिपुष्पकौ काश्यश्च परमेश्वासः शिखण्डी च महारथः धृष्टद्युम्नो विराटश्च सात्यकिश्चापराजितः द्रुपदो द्रौपदेयाश्च सर्वशः पृथिवीपते सौभद्रश्च महाबाहुः शङ्खन्दध्मुः पृथक् पृथक् स घोषो धार्तराष्ट्राणाम् हृदयानिव्यदारयत् नभश्च पृथिवीं चैव तुम व्यनुनादय अथ व्यवस्थिता दृष्टि धारतराष्ट्रकज प्रवृत्ते शस्त्र धनुदम्य पांडव ऋषी के वाक्यदमाह अर्जुन उवाच सेनोरुभ्ये रथम स्थापय मेच्युत यदेता निरीक्षे हंयोद्धु कामस्थिता कैर्मया सह योद्धव्यम अस्ण सुद्य मे धारतराष्ट्रस् दुर्बु प्रिय संजय उवाच एव मुक्त ऋषि केशो गुड़ाकेश भारत सेनयोरुभयोर्मध्ये स्थयि रथोत्तम भीष्मोण प्रमुखता उवाच पार्थपश्यैतान् समवेतान् कुरूनिति तत्रापश्यत् स्थितान् पार्थः पितॄनथ पिता महान् आचार्यान्मातुलान् भ्रातृन् पुत्रन् पौत्रन् सखिंस्तथा श्वशुरान् सुहृदश्चैव सेनयोरुभयोरपि तान् समीक्ष्य स कौन्ते नवस्थितान् कृपया परया विष्टो विशीदन्निदमब्रवीत् अर्जुन उवाच दृष्ट्वे मम स्वजनं कृष्ण युयुत्सुं समुपस्थितम् सीदन्ति मम गात्राणि मुखं च परिशुष्यति वेपथुश्च शरीरे मे रोमहर्षश्च जायते गांडीवम स्रावसते हस्तत कुच्छयि वपरिदायि हते नच्छक्कनोम्य वस्था तुम ब्रह्मती वचमे मना निमित्तानि च पश्यामि विपरितानि केशव नच्छश्रेयो नुपश्यामि हत्वा स्वजनमा हवे विजयं सुखानिच। न कांक्षे विजय कृष्ण न च किो राज्ये नोविंद किं भोगीते नेशाथे कांक्षित नो राज्यं भोगा सुखा चइमे स्थिता युद्धेस्वा धना च आचार्या पितर पुत्र च मातुला मतुला शशुरा पौत्रा श्या संबंधीन सीता नुम्छा घ्नि मधुसूदन अत्रत्रैलोक्यराज्य हेतु तो किन् कृते निहत्य धार्तराष्ट्रान्नः का प्रीतिः स्याज्जनार्दन पापमेवाश्रयेदस्मान् हत्वैतानाततायिनः तस्मान्नर्हा वयम् हन्तुन् धार्तराष्ट्रान् स्वबान्धवान् स्वजनम् हि कथम् हत्वा सुखिनः स्याम माधव यद्यप्येतेन पश्यन्ति लोभोपहतचेतसः कुलक्षयकृतम् दोषम् मित्रद्रोहे च पातकम् कथम् न ज्ञेयमस्माभिः पापादस्मन्निवर्तितुम् कुलक्षयकृतम् दोषम् प्रपश्यद्भिर्जनार्दन कुलक्षये प्रणश्यंते गुलधर्माः सनातना हा धर्मे नष्टे कुलं कृष्णम् अधर्मो भिभवत् अधर्मा भिभवत् कृष्णः प्रदुष्यंति कुलस्त्रिया स्त्रीषु दुष्टाः सुवार्षने जायते वर्णसंकरा सङ्करो नरकायैव कुलघ्नानाम् कुलस्य च पतन्ति पितरोह्येषाम् लुप्तपिण्डोदकक्रियाः दोषेरेतैः कुलघ्नानां वर्णसङ्करकारकैः उत्सद्यन्ते जातिधर्माः कुलधर्माश्च शाश्वताः उत्सन्नकुलधर्मा मनुष्याण जरक नियतातीनुशुश्रुम अहोब तहत्पर्त व्यवसिता वयम् यद्राज्य सुखलोभेन हंत स्वजन मुद्यता प्रतीकारमशस्त्रम् शस्त्रपाणयः धार्तराष्ट्रारणे हन्युस्तन्मे क्षेमतरम् भवेत् एवमुक्तार्जुनः सङ्ख्ये रथोपस्थ उपाविशत् विसृज्य सशरै चापम् शोकसंविघ्नमानसः ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे अर्जुनविषादयोगो नाम प्रथमोऽध्यायः